वक्त्र ब्रह्मा विष्णु महेश्वर देवता। वक्त्र नागस्य पुत्रेण श्रीमत श्रीमान श्रीमत श्रीमान सुशांत चंद्र देव वीरब्रह्मणस्य कस्य धर्मपत्न्या लक्ष्मी प्रिया देवी वर्मण्यावय दम्पतयः तस्याः मम सार्वजनिक गोमाता पूजा कमिटी कर्मकर्तॄणां चन्द्रदातॄणां भक्त साहाय्यकर्तॄणां उपस्थित वृन्दानां देशवासिनां विश्ववासिनां ग्रामवासिनां मनपुर ग्रामवासिनां धर्म अर्थ काम मोक्ष चतुर्वर्ग फल प्राप्ति कामन जात निर्मितः पञ्चदिनात्मक होम नमः विष्णु मठ यज्ञ कर्मणे ततः पञ्चाः स्वपञ्चामृत शुद्धि कर्म पञ्चगव्य शुद्धि कर्मणे कुशवट ग्रहण विनियोग ह्रीं श्रीं वटुकाय नमः। हतसे कुसुमश्याम पद्माक्ष वेदमासस। कदम्बमालिनं कृष्णं ध्यायतानास्त्रिलोकते। चन्दनस्य महापुण्य पवित्र पापनाशन। आपदहरते नित्य लक्ष्मी वर्षते सर्वदा। हरिः ओं नमः। भूर्भुवस्वः दीपधराय नमः, गन्धपुष्पाय नमः, धूपदीपाय नमः, शोभकरण नैवेद्यकारं नमः, गणपतये नमः, गन्धपुष्पाय नमः। नमः नमः धूपदीपाय नमः। साक्षात् सूपकर्ण नैवेद्यम स्वाहा। नैवेद्यार्थयाचमन्यम सदा प्रणादि पञ्चमुद्रापदस्य पुष्पाक्षतं गृहीत्वा। भूतगणादिसेवितः। पितजम्बु फलसारु भक्षण। होमसुतस्तकवीर सकरक। विघ्नेश्वर पाद पङ्कज। ततः सङ्कल्पनमाचरे। ओम विष्णु विष्णु विष्णु। विष्णु विष्णु गङ्गाद्याश्रित तत्रागच्छ गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलकसिनी सुनिधे कुरु। मम कुरुक्षेत्र गया गंगा प्रभास पुष्कराणि चैतानि। पुण्यतिथानि सङ्कल्पकाले भवन्त्यः। ओम विष्णु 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 शुक्लांबर धरं विष्णु शशि। ससेवना चतुर्भुजा। प्रसन्नं वदनं ध्याय। सर्वविघ्ना प्रशान्तय। मति सकल।